ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनमे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै नमः। ॐ नमः शिवाय। ॐ ॐ ॐ ॐ श्रीगुरुभ्यो नमः। मुजिलिचर्ल श्री वेणुगोपाल दत्तात्रेय नमः। ओम नमो नारायणाय। श्री लक्ष्मीनारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवो लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णु विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। इति श्रीलक्ष्मीनारायणाष्टकं सम्पूर्णम्। ॐ नमो नारायणाय। श्री वरदराज स्तोत्रम्। श्रीमद्वरद राजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहारकारी सुगुणवारिधिः अर्ह हरिर्हस्तिगिरीशानो कृतप्रणवदुष्कृतः तत्स्वरूप तृष्णुकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाच्य महामकसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुर्वेगवती सेतुर्विश्वाधिको नगः यथोक्तकारिणामाढ्यो यज्ञब्रोद्यज्ञरक्षकः ब्रह्मकुण्डोत्पन्न दिव्यपुण्यकोटिविमानगः हयवपासुराभिलाधरः वरदाभयहस्ताब्जो वनमाला विराजितः शङ्खचक्रलसत्पाणि शरणागतरक्षकः इमं स्तवन्तु पापघ्नं पुरुषार्थप्रदायकं
हठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवे ध्रुवम् इति नारदपुराणे वरदराजस्तोत्रं सम्पूर्णम्। ॐ नमो नारायणाय। श्रीविष्णुष्टकम्। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोदितं परं पुमां समाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं पीताम्बरभृङ्गनिभं पितामह प्रमुख्य वन्द्यं जगदादिदेवं किरीटकेयूरमुखैः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः श्रीकृतकायमाध्यं पुरन्दराद्यैर्यैरपि वन्दितं सदा मुकुन्दमत्यन्तमनोहरं भजे क्षीराम्बुराशेरभितस्फुरन्तं शयानमाद्यन्तविहीनमव्ययं सच्चेवितं सारसनाभमुच्चैः विघोषितं केशिनिषूदनं भजे भक्तातिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधारमहाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दानवकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं वशीकृतक्ष्मावरमीडितोऽस्मि नमोऽस्तु ते नादवरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि नमोऽस्तु ते नारदपूजिताङ्ग्रे नमो नमस्त्वच्चरणं प्रपद्ये विस्मस्तकमिदं पुण्यं यः पठेद्भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति इति नारायणगुरुविरचितं श्रीविस्मस्तकं सम्पूर्णम्। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। वाक्यवृत्तिः सर्गस्थितिप्रलयेतुमचिन्त्य शक्तिं विश्वेश्वरं विदितविश्वमनन्तमूर्तिं निर्मुक्तबन्धनपानबन्धन नमपार अपार सुखाम्बुराशिं श्रीवल्लभं विमलबोधगणं नमामि यस्य प्रसाददहदेव विष्णुः प्रसादादहमेव विष्णुः मय्येव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मरूपं तस्याङ्घ्रिपद्मं प्रणतोऽस्मि नित्यं तापत्रयार्कसन्तपः कश्चिदुद्विग्नमानसः समाधिसाधनैर्युक्तः सद्गुरुं परिपृच्छति अनायासेन येनास्मान् मुच्येयं भवबन्धनात् तन्मे संक्षिप्य भगवन् कैवल्यं कृपया वदात्। गुरुरुवाच साद्वीते वचनव्यक्तिः प्रतिभाति वदामि ते इदं
तदिति विस्पष्टं सावधानमना शृणु सत्त्वमस्यादिवाक्योत्थं यज्जीव परमात्मनोः सदात्मं विषयज्ञानं तदिदं मुक्तिसाधनं। शिष्य उवाच को जीवः कः परश्चात्मा तादात्म्यं वा कथं तयोः तत्त्वमस्यादिवाक्यं वा कथं तत्प्रतिपादये। गुरुर्वाच अत्र ब्रूमः समाधानं कोऽन्यो जीवस्त्वमेव हि यस्त्वं पृच्छसि मां कोऽहं ब्रह्मैवासि न संशयः। शिष्य उवाच पदार्थमेव जानामि नाद्यापि भगवन् स्फुटम् अहं ब्रह्मेति वाक्यार्थं प्रतिपद्ये कथं वद। गुरुर्वाच सत्यमाह भवानत्र विज्ञानं नैव विद्यते हेतुः पदार्थबोधो हि वाक्यार्थावगतेरिव अंतःकरण तद्वृत्ति साक्षी चैतन्य विग्रहः आनंदरूप सत्य सन् किं नात्मानं प्रपद्यते सत्यानंद स्वरूपं धीसाक्षिणं बोध विग्रहं चिन्तयात्मतया नित्यं त्यक्त्वा देहादिगां धियं रूपादिमान्यतः पिण्डस्ततो नात्मा घटाधिवत् वियदादिमहाभूत विकारत्वाच्च कुम्भवत् अनात्मा यदि पिण्डोऽय मुक्तहेतुबलान्मतः करामलकवता तव करामलकवत्साक्षादात्मानं प्रतिपादय। घटद्रष्टा घटाद्भिन्नः सर्वदा न घटो यदा देहे दृष्टा तदा देहो नागमित्यवधारयत् एवमिन्द्रियदृज्ञाः इन्द्रियाणीति निश्चिनो निश्चिनो मनोबुद्धिस्तदा प्राणो नागमित्यवधारय संगातोऽपि तथा नागमिति दृश्य विलक्षणो द्रष्टारमनुमानेन निपुणो संवृधारय। देहेन्द्रियादयो भाव हानादिव्या प्रतिक्षमाः यस्य सन्निधिमात्रेण सोऽहमित्यवधारय। अनापन्नविकारः सन्नयश्चान्तवदेव यः बुद्ध्यादींश्चालयेत् प्रत्यक्षो योऽहमित्यवधारय। अजडात्मवदा भान्ति यत्सान्निध्या जडापि देहेन्द्रियमनः प्राण सोऽहमित्यवधारय। आगमन्ये मनोऽन्यत्र साम्प्रतं च स्थिरीकृतम् एवं यो वेत्ति धीवृत्तिं सोऽहमित्यवधारय। स्वप्नजागरिते सुप्तिं भावाभावौ धियां तथा यो वेद्य विक्रियः साक्षात् सोऽहमित्यवधारय। घटावभासको दीपो घटाद्य घटादन्यो यथेष्यते देहावभासको देही तदाहं बोधविग्रहः पुत्रवित्तादयो भावा यस्य शेषतया प्रियाः द्रष्टा सर्वप्रियतमः सोऽहमित्यवधारय। परप्रेमास्पदतया मानभूवमहं सदा भूयासमिति यो द्रष्टा सोऽहमित्यवधारय। यः साक्षिलक्षणो बोध त्वं पदार्थः स उच्यते साक्षित्वमपि बोधृत्वा अविकारितयात्परः देहेन्द्रियमनः प्राणा हंकृतिभ्यो
प्राणाहं कृतिभ्यो विलक्षणः प्रोज्झितादेशद्भावविकारस्त्वं पदाविदः त्वमद्दमेवं निश्चित्य सदर्दं चिन्तयेत् पुनः अतद्व्यावृत्तिरूपेण साक्षाद्विधिमुखेन च निरस्ताशेषसंसार दोषोत्स्थूलादिलक्षणः अदृश्यत्वादिगुणकः पराकृततमो मलः निरस्तातिशयनानन्द सत्यप्रज्ञानविग्रहः सत्त्वास्वलक्षणपूर्ण परमात्मेति गीयते सर्वज्ञत्वं परेशत्वं तथा सम्पूर्णशक्तिता वेदैः समज्यते यस्य तद्ब्रह्मेत्यवधारय यज्ञानां सर्वविज्ञानां श्रुतिषु प्रतिपादितं मृदाद्यनेकदृष्टां तैः तद्ब्रह्मेत्यवधारय यदानन्तं प्रतिज्ञाय कृतिस्तत्सिद्धये जगौ तत्कार्यत्वं प्रपञ्चस्य तद्ब्रह्मेत्यवधारय विजिज्ञासत्यया यच्छ वेदान्तेषु मुमुक्षुभिः समज्यतेति यच्छेन तद्ब्रह्मेत्यवधारय जीवात्मना प्रवेशश्च नियन्तृत्वं च नाथान् प्रति श्रूयते यस्य वेदेषु तद्ब्रह्मेत्यवधारय कर्मणां फलदातृत्वं यस्यैव श्रूयते श्रुतौ जीवनाहेतुकर्तृत्वं तद्ब्रह्मेत्यवधारय सत्त्वं पदार्थौ निर्णीतौ वाक्यार्थश्चिन्त्यतेऽधुना तादात्म्यमत्र वाक्यार्थयोरेव पदार्थयो संसर्गो वा विशिष्टो वा वाक्यार्थो नात्र सम्मतिः अखण्डैकरसकसत्तेन वाक्यार्थो विदुषां मतः प्रत्यग्बोधोय आभाति सोद्वयानन्दलक्षणः द्वयानन्दलक्षणः अद्वयानन्दलक्षणः अद्वयानन्दरूपश्च प्रत्यगोद्वैकलक्षणः तद्वैकलक्षणः प्रत्ययोद्बोधैकलक्षणः प्रत्यग्बोधैकलक्षणः इत्थमन्योन्यतात्मादात्म्य प्रतिपत्तिर्यथा भवेत् अब्रह्मत्वं त्वमर्धस्य व्यावर्तेत तदैव हि तदर्धस्य च पारोक्ष्यं यद्येतं किं ततः शृणु पूर्णानन्दैकरूपेण प्रत्यग्बोधोऽवतिष्ठते तत्त्वमस्यादिवाक्यं च तादात्म्यप्रतिपादने लक्ष्यौ तत्त्वं पदार्थौ द्वावुपादाय प्रवर्तते हित्वा द्वौ शबलौ वाक्यं वाक्यार्थबोधने यथा प्रवर्तते स्माभिः सदा वाक्यार्थमादरात् आलम्बनतया भाति योऽस्मत्प्रत्ययशब्दयो अन्तःकरणसंभिन्न बोधसत्त्वं पदाविदः मायोपाधिर्जगद्योनिः सर्वज्ञत्वादिलक्षणः पारोक्ष्यशबलः सत्याध्यात्मकस्तत्पदाविदः प्रत्यक्परोक्षतैकस्य सद्वितीयत्वपूर्णता विरुध्यते यतस्तस्य तस्मात् लक्षणा सम्प्रवर्तते मानान्तरविरोधे तु मुखार्धस्य परिग्रहे मुख्यार्धेना विना भूते प्रतीतिर्लक्षणोच्यते तत्त्वमस्यादि
वाक्येषु लक्षणा भागलक्षणा सोऽहमित्यादि वाक्यस्थ पदयोरिव नापरा अहं ब्रह्मेति वाक्यार्थ बोधो यावृद्धृ बोधो यावद्धृढी भवेत् समाधि सहितस्तावद् असावद् अभ्यसेत् श्रवणादिकं कृत्याचार्य प्रसादेन दृढो बोधो यथा भवेत् निरस्ताशेष संसार निदान पुरुषः सदा विशीर्ण कार्यकरणो भूतसूक्ष्मैरनावृतः विमुक्तकर्म निगडः सद्य एव विमुच्यते प्रारब्ध कर्म वेगेन जीवन्मुक्तो यदा भवेत् किञ्चित् कालमनारब्धा कर्मबन्धस्य संशये निरस्तातिशयानन्दौ वैष्णवं परमं पदं पुनरावृत्तिरहितं कैवल्यं प्रतिपद्यते इति श्रीमत् परमहंस परिव्राजकाचार्यवर्य श्रीमच्छंकराचार्य विरचिता वाक्यवृत्तिः समाप्तम्। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।